पापग्रामध्यानार्पितपुष्पाञ्जलि समर्पयामि। आवाहयामि आवाभनसु स्थापनसु निधानसु नूतनसु फलीकरण अवगुह्य गन्धं नमननवित पुष्पाणि रवस धूपार्थ पुष्पदीपार्थ पुष्पदीपद्रवस्त्र पल्य पुष्पाणि रवस ॐ क्षणं कृष्णं सर्वधारणं चाबुधन ॐ अग्निदूतस्मरणे अभय पापपूर्वे देवानां नाशाय पापनामं स्वाहा। ॐ प्राणाय संगमनाय ध्यानं दमसुराय स्वाहा। नैऋत्यं स्वाहा। सुधा। ॐ प्रजापतये स्वाहा। प्रजापतये पूर्वाधार। ଭଲ ଭଲ ଘାଣ୍ଟ, ଭଲ ଘାଣ୍ଟ, ଭଲ ଘାଣ୍ଟ। ଘାଣ୍ଟ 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 ଘାଣ୍ଟ। ସ୍ୱାହା ସୁମାୟ ଉତ୍ତର ପୂର୍ବାଧେ ସ୍ୱସ୍ତି ପୁଣ୍ୟ ପୁଣ୍ୟ। କ୍ଷୀରି ଲାଗିଲା, କ୍ଷୀରି ଲାଗିଲା, କ୍ଷୀରି ଲାଗିଲା। ଶାନ୍ତି ହୋନ୍ତୁ। ସୀମା ଅଦ୍ୟ ଦିବସେ ମା ଭଗବତୀ ଭଟ୍ଟାରିକା ପୂଜା ନାନାଦି ଦେବତା ପୂଜା ହବନାଦି କର୍ମ ସଂପୂର୍ଣ୍ଣ ଆରମ୍ଭ। ନମସ୍କାର କରନ୍ତୁ। ଯଥାସୁ ସର୍ବେ ନବ ପ୍ରଭାୟ ଶୁଭಂ ଭବତୁ, ଶୁଭಂ ଭବତୁ, ଶୁଭାନେ ଭବତୁ। ଓಂ ଭୂ ସ୍ୱାହା ମଗ୍ନये ଓಂ ଭୁବ ସ୍ୱାହା ଭୁବାୟତେ ଓಂ ସ୍ୱ स्वाहा शरीरं सूर्याय ॐ भूर्भुवः स्व स्वाहा अग्निवायु सूर्यभ्य ॐ तन्नो अग्निवरुण सविता देवस्य रमसिता स्वाहा अग्निवरुणाभ्यां ॐ सत्व षष्ठिवरुणारं भीमुलिकं सुमादेवी स्वाहा अग्निवरुणाभ्यां ॐ हे स्वाहा अग्नये ও যেতে শতবর্ষ সহস্র अत्यसंत स्वाहा विष्णु स्वाहा वरुणाय ॐ प्रजापतये स्वाहा प्रजापतये। ଆଗ୍ନେକା ଗରୁଡ଼ ଧ୍ୱଜ ବରାହ ଦକ୍ଷିଣ ପାକୁ ନାରସିଂହ ହେତୁ ନୈଋତେ ବାରୁଣ କେଶବ ରକ୍ଷେ ବାୟକଂ କବି ସୂଦନ ଉତ୍ତରେ ଶିଖର ପାକୁ ଈଶାନ୍ୟ ବାମନ ଊର୍ଦ୍ଧ୍ୱେ ଗୋବର୍ଦ୍ଧନ ରକ୍ଷେ ଅଧୋ କେଶବ ଏବଂ ଦଶ ଦିଶ ରକ୍ଷେ ବାସୁଦେବ ଜଗଦ୍ଗୁରୁ ଦକ୍ଷିଣେ ଚ ପୁରତ ସଂଘ ପୃଷ୍ଠେ ଚ ସରିସୃହ ବାମ ପାର୍ଶ୍ୱ ଗଦା ରକ୍ଷେ ଦକ୍ଷିଣେ ଚ ସୁଦର୍ଶନ ରକ୍ଷେ ବ୍ରହ୍ମାଣଂ ପାଦୁ ବାମନ ଋଗ୍ବେଦ ମୁଚିତ ରକ୍ଷେ ଯଜୁର୍ବେଦ ରକ୍ଷେ ଚ ରାମଚନ୍ଦ୍ର ଧାରକ୍ଷେ ଅଗ୍ରବଣତୁ ବାମନ ଯଜମାନ ସମୁଦ୍ରିକ ପୁଣ୍ଡରିକ ଗଣପତୁ ଉପବିଷ୍ଟାଦି ରକ୍ଷେ ରକ୍ଷାନୁ ତତ୍ସର୍ବଂ ପ୍ରାୟତାಂ ହରିः। हस्ते पुष्पाकति गृहीत्वा गणपति देवतां प्रार्थयेत्। ॐ विघ्नदन्त निवारणे कतरणी विघ्नाटवी हव्यवा विघ्न व्याळकुलाभिमान गरुड विघ्नेक पंचानन विघ्न अङ्गगिरिप्रभेदन कवि विघ्नाम्बुजेर्भारवो विघ्न पवन विघ्नेश्वर पातु नः। विघ्नेश्वर समर्पयामि। आद्यनासन पादासन पाद्य अर्घ्य धूपदीप स्वाद्यधारणैवेद्य स्वाहा। ॐ गणानन्दं भवामहे स्वाहा गणपतये। ॐ गणानन्दं गणपति भवामहे गणानन्दं भवामहे भवामहे वसो स्वाहा गणपतये। ॐ गणानन्दं गणपति भवामहे गणानन्दं भवामहे भवामहे वसो स्वाहा गणपतये। ॐ गणानन्दं गणपति भवामहे गणानन्दं भवामहे भवामहे वसो स्वाहा गणपतये। ॐ गणानन्दं गणपति भवामहे गणानन्दं भवामहे भवामहे वसो स्वाहा गणपतये। हस्ते पुष्पाकि गृहीत्वा नारायण प्रार्थये। कस्तूरितिलकुण्डलाटपटके वक्षस्थले कौस्तुभ। सर्वांग हरिचंदन सुललित कंठे मुक्तावळी गोपाळ चुडामणी नारायणाय भूमने धारण समर्पयामि आज्ञासनपादासन स्वाहा। ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सौभूमि स्वाहा नारायणाय। ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सौभूमि संगुणम स्वाहा नारायणाय। ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सौभूमि संगुणम स्वाहा नारायणाय। ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सौभूमि संगुणम स्वाहा नारायणाय। ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सौभूमि संगुणम स्वाहा नारायणाय। अस्मे पुष्पाकृतं कृत्वा भगवान महारुद्र प्रार्थये। ओम नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुभाय दिगम्बराय तस्मै नकाराय नमः शिवाय। शिवाय पुष्पामि आद्यनाशनवादासन पाद्य स्वाहा। ओम नमस्ते रुद्रमण्डलमुक्ते नमो बाहुभ्यां नमः स्वाहा शिवाय। नमस्ते रुद्रमण्डलमुक्ते नमो बाहुभ्यां नमः स्वाहा शिवाय। ओम नमस्ते रुद्रमण्डलमुक्ते नमो बाहुभ्यां नमः स्वाहा शिवाय। ओम नमस्ते रुद्रमण्डलमुक्ते नमो बाहुभ्यां नमः स्वाहा शिवाय। ओम नमस्ते रुद्रमण्डलमुक्ते नमो बाहुभ्यां नमः स्वाहा शिवाय। नमस्ते शरणे शिविकानुपते नमस्ते जगद्व्यापी स्वरूपे नमस्ते नमस्ते सदानंदरूपे नमस्ते जगता त्रित्राहि दुर्गे। अंबिका देवी अंबिका ध्यान समर्पयामि आद्यन आसन पादासन पार्थिव अर्घ्य गंध पुष्प धूप दीप हे स्वाद्य धारण अर्घ्य स्वाहा। ओम अम्बे अंबिका मालिके नमः आदित्य स्वाहा अंबिकाहि। ओम अम्बे अंबिका मालिके नमः आदित्य स्वाहा अंबिकाहि। ओम अम्बे अंबिका मालिके नमः आदित्य स्वाहा।